शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम सरल संस्कृत गीताश्रवणाय सर्वेषां स्वागतम्। इदानीं वयम् अष्टादशाध्यायं पठामः। अष्टादशाध्याये 12 श्लोकपर्यन्तम् आगतम्। 12 श्लोकः अस्माभिः पठितः गतकक्षायाम्। श्लोकः एवमासीत्। अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्यत्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित् इति श्लोकः आसीत्। अत्र विषयः कः? अत्र श्रीकृष्णः पुनः कर्मयोगस्य विश्लेषणं करोति इति ज्ञातव्यम् अस्माभिः। प्रथमतया किं ज्ञातव्यम् इत्युक्ते अत्र पुनः कर्मयोगस्य विश्लेषणमेव करोति श्रीकृष्णः। कस्मात् कारणात्? अर्जुनाय कर्मयोगः एव वक्तव्यः खलु। तव कर्मणि एव अधिकारः, कर्मण्येव अधिकारस्ते इति उक्तवान् खलु। अत एव कर्म नाम किम् इति कर्मणः विश्लेषः करणीयः। कर्मफलं कथं भवति, कर्मफलं कस्य भवति कस्य न भवति इति सर्वमपि तत्र तस्य विषयस्य विवेचनं करणीयं खलु। तदेव श्रीकृष्णः करोति। कर्मणः फलं कथं भवति? देहभृता देहभृता इत्युक्ते देहाभिमानवान् कर्माणि त्यक्तुं न शक्नोति। केवलं आत्मज्ञानी एव सर्वाणि कर्माणि त्यक्तुं शक्नोति। देहाभिमानवान् कर्माणि कर्तुं न शक्नोति। परन्तु सर्वे सर्वे जनाः अपि कर्मफलत्यागं कर्तुं शक्नुवन्ति। सर्वे जनाः अपि यद्यपि अज्ञानी वा अज्ञानी भवति चेदपि कर्मफलत्यागं कर्तुं शक्नोति। कस्मात् कारणात् इत्युक्ते चित्तशुद्धिप्राप्त्यर्थं कर्मफलत्यागं कर्तुं शक्नोति। अत एव अनन्तरं 12 श्लोके किम् उक्तम्? कर्मणः फलं सर्वदा त्रिविधं भवति। कथं त्रिविधम् इत्युक्ते अनिष्टं भवति, इष्टं भवति, मिश्रं भवति। अनिष्टं किमपि वयं दूरं गन्तुम् इच्छामः। अनिष्टफलं भवति चेत् दूरे स्थातुम् इच्छामः। इष्टं फलं भवति चेत् स्वीकर्तुम् इच्छामः। मिश्रमं फलं तत्र अस्माकं किमपि किं तत्र चाय्स् नास्ति एव, स्वीकरणीयमेव भवति, अनुभोक्तव्यमेव भवति। सुखं वा दुःखं वा द्वावपि अनुभोक्तव्यौ भवतः। एवं स्थितिः। परन्तु एतत् सर्वमपि कस्य भवति? अत्यागिनां भवति। भवति अत्यागिनां प्रेत्य। भवति अत्यागिनाम्। अत्यागी इत्युक्ते कर्मफलत्यागी अथवा सर्वकर्मसन्न्यासी इत्यपि शङ्कराचार्याः वदन्ति। अनन्तरपादे किं वदन्ति? न तु सन्न्यासिनां क्वचित्। सन्न्यासिनाम् इत्यत्र शङ्कराचार्याणां भाष्ये केवलज्ञाननिष्ठानाम् इति उक्तम्। परन्तु अन्ये व्याख्याकाराः न केवलं ज्ञाननिष्ठाः अपि तु कर्मयोगिनः अपि तत्र स्वीकर्तव्याः। कर्मयोगी अपि तत्र ग्रहीतुं योग्यः इति ते लिखितवन्तः। तदपि सत्यमेव। कस्मात् कारणात्? अत्र सन्दर्भः कर्मयोगः एव खलु। ज्ञानिविषये न काचित् शङ्का। ज्ञानिविषये कर्मफलं भवति वा न वा इति न काचित् शङ्का अस्ति। परन्तु कर्मयोगिविषये कर्मयोगः अत्र विश्लेषणीयः खलु। कर्मयोगस्य एव विश्लेषणं तत्र विवक्षितम्। अत एव कर्मयोगी अपि तत्र ग्रहीतुं योग्यः इति कैश्चित् लिखितमस्ति। तदपि युक्तमेव इति मन्ये। न तु सन्न्यासिनाम् इत्युक्ते केवलज्ञानिष्ठः एकः। अनन्तरं च कर्मफलसन्न्यासी अपि गौणवृत्त्या गौणसन्न्यासी भवति खलु, गौणत्यागी भवति खलु। सर्वकर्मफलत्यागी अपि गौणत्यागी एव अथवा गौणसन्न्यासी एव। अत एव सोऽपि ग्रहीतुं योग्यः इति अस्माभिः ज्ञातव्यः। अनन्तरश्लोके अपि कर्मयोगस्य एव विश्लेषणम् एवम् अनुवर्तते। कर्मयोगस्य एव विश्लेषणम् अनन्तरश्लोकेषु अपि अनुवर्तते। कस्मात् कारणात् इत्युक्ते अर्जुनाय कर्मयोगः एव तत्र बोद्धव्यः खलु। एवम्। अनन्तरश्लोकं पठतु श्रीनिवास। 13 श्लोकः। तथैव च पञ्चैतानि महाबाहो कारणानि निबोध मे साङ्ख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम्। पञ्च एतानि
महाबाहो हे महाबाहो इति अर्जुनाय सम्बोधनमस्ति। कारणानि निबोध मे। मे इत्युक्ते मम वचनात् निबोध जानीहि इति। सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् इति एक एव शुद्धः। सर्वकर्मणाम् इत्युक्ते शरीरे सर्वेषां कर्मणां सर्वकर्मणाम् इति। पंच एतानि महाबाहो कारणानि निबोध मे। मे हे महाबाहो मम वचनात् पंच एतानि पंच कारणानि निबोध। कुत्र उक्तानि? सांख्ये उक्तानि। सांख्यशब्दस्य विशेषणं कृतान्ते इत्यपि उक्तं। सांख्यं किं कृतान्तं किं? सांख्यः कः कृतान्तः कः इति ज्ञास्यामः। सांख्ये कृतान्ते प्रोक्तानि। कुत्र प्रोक्तानि इत्युक्ते सांख्ये प्रोक्तानि। कस्मात् कारणात्? सर्वकर्मणां सिद्धये प्रोक्तानि। सर्वकर्मणां सिद्धिविषये अथवा निर्वहणार्थं, सर्वकर्मणां निर्वहणार्थं पञ्च तत्र कारणानि सन्ति। सर्वेषां कर्मणां निर्वहणाय पञ्च कारणानि सन्ति। कारणानि कानि इत्युक्ते इति अनन्तरश्लोके वक्ष्यति। इदानीं पञ्च एतानि महाबाहो सर्वेषां कर्मणां कर्ता कः इति विश्लेषणीयः खलु। शरीरेन्द्रियसङ्घातः एव कर्ता अथवा आत्मा कर्ता वा इति। जीवः कर्ता वा शरीरेन्द्रियसङ्घातः कर्ता वा इति अत्र प्रश्नः। शरीरेन्द्रियसङ्घातः एव कर्ता। अहं प्रथमतः एव वदिष्यामि, तत्र सस्पेन्स् मास्तु। अन्ते किं वदति इत्युक्ते आत्मनि कर्तृत्वं वा भोक्तृत्वं वा न भवति। शरीरेन्द्रियसङ्घातः एव कर्ता भोक्ता च इति अत्र उद्देशः। अन्ततो गत्वा उद्देशः कः अथवा सन्देशः कः इत्युक्ते शरीरेन्द्रियसङ्घातः एव अत्र कर्ता भोक्ता। आत्मनि कर्तृत्वं वा भोक्तृत्वं वा न भवति इति अत्र विषयः। पञ्च अत्र किम्? अत्र एकं साधारणं नियमं, कश्चन साधारणनियमः वर्तते। तं नियमं श्रीकृष्णः अस्मिन् श्लोके वदति। साधारणनियमः वर्तते खलु। सर्वेषां कारणानां, सर्वेषां कर्मणां कारणानि भवन्ति। कानि तानि कारणानि इत्युक्ते अत्र कुत्र उक्तानि? सांख्ये प्रोक्तानि। सांख्ये, सांख्यम् इत्युक्ते न तु कापिलसाङ्ख्यं। कपिलमहर्षेः साङ्ख्यं वर्तते खलु, तत् न उक्तम् अत्र विवक्षितम्। अपि तु साङ्ख्यं द्वितीयाध्याये तु उक्तम्। अर्थात् सम्यक् ख्यायते आत्मतत्त्वमनेन इति साङ्ख्यम् इति तत्र अर्थः खलु। साङ्ख्यशब्दस्य अर्थः कः? सम्यक् ख्यायते आत्मतत्त्वमस्मिन् इति साङ्ख्यम्। कुत्र आत्मतत्त्वं ज्ञायते इत्युक्ते वेदान्तशास्त्रे। वेदान्तशास्त्रस्य अन्यत् नाम किम् इत्युक्ते कृतान्तः इति। कृतान्तः इति। कृतम् इत्युक्ते किम्? कृतम् इत्युक्ते कर्म। कृतम् इत्युक्ते कर्म। कृतान्तः इत्युक्ते कृतस्य अन्तः। कर्मणः अन्तः कुत्र भवति? कदा भवति इत्युक्ते कर्मणः अन्तः इत्युक्ते कर्मणः परिसमाप्तिः अथवा कर्मणः समाप्तिः। नैष्कर्म्यसिद्धिः इत्यपि वक्तुं शक्नुमः। नैष्कर्म्यसिद्धिः इति किञ्चित् किं प्रौढः शब्दः, तत् त्यजामः इदानीं मास्तु। परन्तु कर्मण किं कृतस्य अन्तः परिसमाप्तिः कुत्र कदा भवति इत्युक्ते ज्ञानप्राप्त्यनन्तरमेव भवति खलु। ज्ञानप्राप्त्यनन्तरमेव सर्वेषां कर्मणाम् अन्तः भवति। ज्ञानी कर्माणि करोति वा न वा तस्य इष्टं भवति। केचन जनाः प्रारब्धकर्मवशात् राज्यपालनं कुर्वन्ति, यथा जनक राम इत्यादयः। केचन कर्मनिष्ठाः भवन्ति, वसिष्ठ इत्यादयः। केचन सम्पूर्ण कर्माणि सर्वाण्यपि त्यजन्ति, यथा शुकः इत्यादयः। एवं सर्वे जनाः ज्ञानिनः बहुविधाः भवन्ति खलु। अत्र साङ्ख्ये कृतान्ते, कृतस्य कर्मणः अन्तः। यद्यपि ते कर्माणि कुर्वन्ति, तत्र कर्म वर्तते परन्तु कर्ता न वर्तते। अत एव तेषां कर्म किं भवति? अकर्म भवति इति अस्माभिः दृष्टं। तत्र कन्फ्यूजन्, तत्र किमपि न कश्चित् संशयः मास्तु। जनकः कर्माणि करोति खलु इति अस्माकं मनसि शङ्का आगच्छति। परन्तु जनकः यद्यपि कर्माणि करोति, तानि कर्माणि अकर्म एव भवन्ति। अकर्म। कर्मण्यकर्म यः पश्येत् इति श्लोकः वर्तते खलु। तत्र अस्माभिः दृष्टमेव। यद्यपि ज्ञानी कर्माणि करोति, कर्माणि सन्ति, परन्तु कर्ता न भवति। कर्तृत्वभावनारहितः कर्माणि करोति इति कारणात् तत् कर्म अकर्म भवति इति अस्माभिः ज्ञातव्यमस्ति। तत्र साङ्ख्ये कृतान्ते
कृतस्यान्तः कृतान्तः अर्थात् वेदान्तशास्त्रम् वेदान्तशास्त्रमेव तत्र किं वेदान्तशास्त्रे एव कर्मणां समाप्तिविषये तत्र उक्तं खलु एवं साङ्ख्ये कृतान्ते प्रोक्तानि कर्मणः समाप्ति अत्र भवति इति कारणात् अत्र साङ्ख्यं किं करोति अविद्यां निवर्तयति साङ्ख्ये साङ्ख्यशास्त्रं किं करोति सम्यक् विश्लेषणं कृत्वा अहं कः अहमित्युक्ते शरीरेन्द्रियसङ्घातः अहम् अन्नमयकोशो वा मनो प्राणमयकोशो वा मनोमयकोशो वा विज्ञानमयकोशो वा आनन्दमयकोशो वा इति विश्लेषणं कृत्वा अन्ततो वदति एतत् सर्वमपि तत्र एतानि सर्वाण्यपि बाधितानि भवन्ति सर्वमपि तत्र निषिध्य एतत् सर्वमपि निषिध्य अथवा निषेधं कृत्वा किं त्वम् आत्मस्वरूपः इत्येव वेदान्तशास्त्रं वदति खलु तदेव अत्र ज्ञातव्यमस्ति अविद्यावशादेव अविद्या काम कर्म इति शङ्कराचार्याणां वाक्यं वर्तते अविद्यावशादेव कामः भवति कामवशादेव कर्माणि करोति कर्मवशादेव पुनः जन्म प्राप्नोति पुनः अविद्या अनुवर्तते एव अविद्या अनुवर्तते पुनः कामः पुनः कर्म पुनः अविद्या पुनः कामः पुनः कर्म एवं अनुवर्तते एव अत एव अविद्यायाः निवर्तनेन किं भवति कर्माणि अपि सर्वाणि अपगच्छन्ति कर्माणि सर्वाणि यद्यपि कर्माणि भवन्ति अकर्म एव भवति इति अत्र विषयः साङ्ख्ये कृतान्ते प्रोक्तानि वेदान्तशास्त्रे प्रोक्तानि इति साङ्ख्यं नाम वेदान्तशास्त्रम् एवमेव कृतान्तः नाम वेदान्तशास्त्रमेव तत् पञ्च तत्र उक्तानि कानि कारणानि उक्तानि सर्वेषां कर्मणां सिद्धये इत्युक्ते सर्वेषां कर्मणां निर्वहणार्थं फलसिद्ध्यर्थं च पञ्च कारणानि भवन्ति कानि तानि इति अनन्तरश्लोके श्रीकृष्णः वदति अनन्तरश्लोकं पठतु श्रीनिवास अत्रैव अधिष्ठानम् आचार्य अधिष्ठानं तथा कर्ता करणं च पृथग्विधम् विविधाश्च पृथक् चेष्टा दैवं चैवात्र पञ्चमम् अधिष्ठानं तथा कर्ता करणं च पृथग्विधम् पृथग्विधमिति एक एव पृथक् पृथक् विधम् पृथग्विधम् नानाप्रकारः इति नानाप्रकारम् विविधाः च पृथक् चेष्टाः चेष्टाः दैवं च एव अत्र पञ्चमम् इति दैवं पञ्चमं भवति इति अत्र पञ्च कारणानि अत्र अस्मिन् श्लोके उक्तानि अत्रापि कर्मयोगस्य विश्लेषणमेव अस्मिन् श्लोके अनुवर्तते इति अस्माभिः ज्ञातव्यम् कर्मयोगस्य विश्लेषणं कृत्वा अनन्तरम् अन्ततो गत्वा श्रीकृष्णः किं वदति कर्मयोगस्य अनुष्ठानेन तव कर्मफलं न भवति तव युद्धं स्वधर्मपालनं पापाय इति त्वं चिन्तयसि खलु एवं मा चिन्तय इति अत्र सन्देशः अर्जुनाय अधिष्ठानं तथा कर्ता अधिष्ठानं नाम किम् अधिष्ठानं नाम अत्र शङ्कराचार्याणां भाष्यं पश्यामः चेत् किं भाष्यमेकमेव एकवारं पश्यामः शरीरमेव अधिष्ठानम् इत्युक्ते शरीरमेव भाष्यम् एकवारं पश्यामः अधिष्ठानम् अत्र इच्छा द्वेष सुख दुःखादीनाम् अभिव्यक्तेः आश्रयः अधिष्ठानं शरीरमिति ते लिखन्ति उत्तमं वाक्यम् इच्छा द्वेष सुख दुःख ज्ञानादीनाम् अभिव्यक्ति इत्युक्ते तेषां सर्वेषामपि ज्ञानं भवति अत्र कुत्र भवति इत्युक्ते शरीरे एव भवति अनुभवः अपि तत्रैव भवति सर्वेषां कर्मणां सुखदुःखानाम् अनुभवः कुत्र भवति इत्युक्ते शरीरे भवति एवम् अधिष्ठानं पुण्यः पापक अत एव न्यायशास्त्रे एकं वाक्यं वर्तते खलु भोगायतनं शरीरम् इति शरीरस्य लक्षणं निर्वचनं वर्तते शरीरं नाम किम् इत्युक्ते भोगायतनं शरीरं कस्य भोगः इत्युक्ते पुण्यपापकर्मणां फलभोगः सर्वा अनेकेषु जन्मसु अनेकानि कर्माणि कृतानि अस्माभिः सञ्चितकर्म वर्तते सञ्चितकर्मवशात् जन्म प्राप्य तत्र कर्म प्राप्यते येन कर्मणा तत्र जन्म प्राप्यते तस्य नाम प्रारब्धं कर्म इति तस्य नाम भवति खलु एवम् अधिष्ठानं नाम शरीरं तथा कर्ता
कर्ता नाम कः? अहम् अहम् इति यत्र अस्माकं मनसि स्फुरणं वर्तते खलु, अत्र बेल्लंकोण्डराय रामरायकविव्याख्याने तेषां व्याख्यानं वर्तते खलु, शङ्कराचार्याणां भाष्यस्य उपरि भाष्यार्कप्रकाशिका इति तेषां व्याख्यानं वर्तते। भाष्यार्कप्रकाशिकायां ते वदन्ति अन्तःकरणं द्विधा वर्तते इति ते वदन्ति। अन्तःकरणं द्विधा इति कथम् इत्युक्ते अहं वृत्तिः, इदं वृत्तिः इति। अहम् अहम् इति स्फुरणं वर्तते एकत्र, अन्यत्र इदम् इदमिति, इदं पुस्तकम्, इदं लड्डुकम्, इदं जिलेबी इति वा किमपि अस्माकं पुरतः यानि यानि वस्तूनि सन्ति तेषां विषये इदम् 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 इति अयं दीपः, इदम् अन्यत् इयं लेखनी इत्येवम् अस्माकं पुरतः स्थितानां वस्तूनां विषये इदम् इदम् इति स्फुरणं भवति। परन्तु एतत् अहं जानामि इति अहं स्फुरणमपि भवति। एवम् अस्माकम् अन्तःकरणे द्विविधं भवति इति अन्तःकरणं द्विधा इति ते लिखन्ति। विज्ञानमयः, विज्ञानमयः इत्युक्ते अहं भोक्ता अहं कर्ता इति विज्ञानमयकोशः खलु। अनन्तरं च मनोमयकोशः, मनः करणं। मनः करणम् इत्युक्ते मनः इन्द्रियाणि, इन्द्रियाणि यत्र वस्तूनि पश्यन्ति, इन्द्रियाणि वस्तूनि गृह्णन्ति, तत्र मनः तान् विषयान्, मनः बुद्धिश्च एतत् उपादेयम्, एतत् सुखप्राप्तिहेतुः इत्येवं मनः चिन्तयति खलु। अनन्तरं च अहं कर्ता अहं भोक्ता इति अहं वृत्तिः वर्तते। अहम् अत्र इति यत् वर्तते तदेव अत्र कर्ता, कर्ता तस्मिन्नेव कर्तृत्वं च भोक्तृत्वं च तस्मिन्नेव वर्तेते। अधिष्ठानं तथा कर्ता, करणञ्च पृथग्विधं। करणं, करणमित्युक्ते इन्द्रियाणि, इन्द्रियाणि सर्वाण्यपि अस्माकम्, अर्थात् विषयाणां ग्रहणे साधनानि। विषयाणां ग्रहणे त्वक् चक्षुश्रोत्र जिह्वा रसना इति पञ्च इन्द्रियाणि सन्ति खलु। त्वक् चक्षुश्रोत्र जिह्वा रसनं, जिह्वा घ्राणम् इति, त्वक् चक्षुश्रोत्र जिह्वा घ्राणम् इति सन्ति खलु। तानि सर्वाण्यपि इन्द्रियाणि, ज्ञानेन्द्रियाणि। अत्र न केवलं ज्ञानेन्द्रियाणि अपि तु कर्मेन्द्रियाणि अपि उक्तानि। शङ्कराचार्याः वदन्ति करणञ्च पृथग्विधम् इत्युक्ते नानाप्रकारम्। अत्र नानाप्रकारं तत् 12 इति लिखन्ति। 12 करणानि पृथग्विधम् इत्युक्ते 12 द्वादश कथम् इत्युक्ते 5 ज्ञानेन्द्रियाणि, 5 कर्मेन्द्रियाणि, मनः बुद्धिश्च इति ते लिखन्ति। एवं करणञ्च पृथग्विधम्। तत्र अहङ्कारः अन्यः, मनः बुद्धिश्च इत्येवम् उक्तं, परन्तु अहङ्कारः न उक्तः। अहङ्कारः कर्ता इति शब्दे तत्र गतः। एवञ्च करणञ्च पृथग्विधम्। अत्र करणानां विषये मधुसूदनसरस्वती महाशयः लिखन्ति, इन्द्रियाणाम् अनुग्राहकदेवताः इति लिखन्ति। इन्द्रियाणाम् अनुग्रह, अत्र विविधाश्च पृथक् चेष्टाः, दैवम् अन्तिमपादे आगच्छति। करणञ्च पृथग्विधम् न विषयाणां ग्रहणे विविधाश्च पृथक् चेष्टाः। विविधाः चेष्टाः, चेष्टाः इत्युक्ते कर्माणि, चेष्टाः। अत्र प्राणमयकोशः खलु, प्राणमयकोशः एव शक्तिं, शक्तेः कारणं प्राणमयकोशः एव। शरीरम् इति शब्देन अन्नमयकोशः उक्तः। कर्ता इति शब्देन अहङ्कारः, तत्र विज्ञानमयकोशः उक्तः। करणम् इति शब्देन मनः करणं, तत्र तत्र मनोमयकोशः उक्तः। इदानीं विविधाः पृथक् चेष्टाः कथं भवन्ति? अस्माकं शरीर इन्द्रियाणि सन्ति खलु, किं वाक् पाणि पाद पायु उपस्थ इति कर्मेन्द्रियाणि सन्ति खलु। वाक् पाणि पाद पायु उपस्थ इति तानि सर्वाण्यपि प्राणशक्तिवशात् ते कर्माणि कुर्वन्ति खलु। अत्र प्राणमयकोशः उक्तः इत्यपि तत्र बेल्लंकोण्ड रामरायकविव्याख्यायां तत्र ते तत्र सूचयन्ति। अत्र अत्र 4 कोशाः अत्र उक्ताः इति। विविधाश्च पृथक् चेष्टाः, दैवञ्चैवात्र पञ्चकम्। दैवं पञ्चमम्। दैवम् इत्युक्ते देवसम्बन्धि दैवं खलु। देवः अन्यत् शब्दः, दैवम् इति अन्यत् शब्दः। दैवम् इत्युक्ते देवसम्बन्धि, अर्थात् दैवम् इत्युक्ते कदाचित् कस्मिन् सन्दर्भवशात् एकस्मिन् सन्दर्भे तत्र पुण्यपापकर्म इत्यपि स्वीकुर्मः।
अनन्तरं च अस्माकं दैवं दिष्टं भागधेयम् इति तस्माकं कर्म इत्यपि कर्मफलम् इत्यपि स्वीकर्तुं शक्यते। अत्र दैवम् इत्युक्ते शङ्कराचार्याणां भाष्ये आदित्यादि इति लिखन्ति ते चक्षुरादि अनुग्राहकदेवताः इति। विविधाश्च पृथक् चेष्टाः वायवीयाः प्राणापानाद्यः दैवं चैव तत्र पञ्चमम्। आदित्यादि चक्षुरादि अनुग्राहकम् इति ते लिखन्ति। आदित्यादि आदित्यः इत्यादयः इत्यादयः इत्युक्ते अस्माकं कर्मेन्द्रियाणां ज्ञानेन्द्रियाणामपि अनुग्राहकदेवताः सन्ति इति तत्र वेदान्तशास्त्रे साक्षात् न पश्यामः परन्तु अनन्तरग्रन्थेषु वयं पश्यामः पुराणेषु इति। पुराणेषु किम् उक्तम् इत्युक्ते वाक् पाणिपाद वायु उपस्थ इति पञ्च कर्मेन्द्रियाणि सन्ति खलु तेषाम् अनुग्राहकदेवताः के इत्युक्ते वाक् तत्र वाचः किम् अनुग्राहकदेवता वह्निः इति। वह्निः अग्निः अग्निर्वाग् भूत्वा मनः किम् अग्निर्वाग् भूत्वा मुखं प्राविशतु इति एकं वाक्यं वर्तते। अग्निः वाग् भूत्वा मुखं प्राविशतु इति। अग्निः अग्नि इति अनुग्राहकदेवता। एवमेव पाणिः तस्य अनुग्राहकदेवता इन्द्रः सर्वाणि कर्माणि करोति इति। पादः चलनं चलनं तत्र वर्तते। तत्र उपेन्द्रः इत्युक्ते विष्णुः। विष्णुः पादानाम् अथवा पादयोः अधिष्ठानदेवता कः इत्युक्ते विष्णुः। पायुः वायुः इत्युक्ते अपान स्थानम् उदस्थानमिति। तत्र मित्रः इत्युक्ते सूर्यः। कथं सूर्यः तत्र अधिष्ठानदेवता अहं न जानामि परन्तु सूर्यः अत्र अधिष्ठानदेवता इति। उपस्थ शब्दस्य उपस्थस्य अधिष्ठानदेवता प्रजापतिः इति। प्रजापतिः इति सन्तान उत्पत्तिः तत्र विषयः खलु। अत एव तत्र मधुसूदनव्याख्यायाम् एतत् तत्र लिखितमस्ति। वाक्पाणिपादपायूपस्थानाम् वह्नि इन्द्र उपेन्द्र मित्र प्रजापतयो अधिष्ठानदेवताः इति। वाक्पाणिपादपायूपस्थानाम् वाक् पाणि पाद पायु उपस्थ तेषाम् वह्नि इन्द्र उपेन्द्र मित्र प्रजापतयः इति ते लिखन्ति। अनन्तरं च मनोबुद्ध्योः मनः बुद्धिः इति अन्यत् वर्तते खलु। अन्यद्वयम् मनसः अधिष्ठानं कः इत्युक्ते चन्द्रः। बुद्धेः अधिष्ठानदेवता कः इत्युक्ते बृहस्पतिः इति। अनन्तरं च मनोबुद्ध्योः इन्द्र बृहस्पति इति। बृहस्पतिः बृहस्पति इति खलु। एवम् इन्द्र बृहस्पति तयोः अधिष्ठानदेवौ इति। मनसश्च अधिष्ठानदेवता चन्द्रमा मनसो जातः इति वर्तते खलु। एवं मनसः अधिष्ठानदेवता चन्द्रः बुद्धेः अधिष्ठानदेवता बृहस्पतिः इति। सर्वेषाम् इन्द्रियाणाम् अस्माकम् इन्द्रियाणां सर्वेषामपि अधिष्ठानदेवताः सन्ति। तेषाम् अनुग्रहः अपि अपेक्षितः। यदि मम अक्षिः सम्यक् कर्म करोति इत्युक्ते तत्र चक्षोः अधिष्ठानदेवता कः? चक्षोः अधिष्ठानदेवता सूर्यः वर्तते। वाक् यदि अहं सम्यक् वदामि चेत् मम वाचः अधिष्ठानदेवता कः इत्युक्ते अग्निः एव। एवं पाणि कर्माणि करोति इत्युक्ते तत्र अधिष्ठानदेवता इन्द्रः इति इत्येवं सर्वत्र ज्ञातव्यमस्ति। अत्र कः विषयः इत्युक्ते अत्र किं विवक्षितम् अत्र सन्देशः कः इत्युक्ते एतानि सर्वाण्यपि शरीरेन्द्रियसङ्घाते एव शरीरेन्द्रियसङ्घातः एव अत्र वर्णितः। शरीरेन्द्रियसङ्घातः सर्वः अपि अविद्याकल्पितः इति। एतानि सर्वाण्यपि अविद्याकल्पितानि इति अत्र विषयः। पूर्वमपि अस्माभिः दृष्टं तृतीय अध्याये एव। तृतीये अध्याये किं दृष्टं? प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः। प्रकृतेः गुणैः क्रियमाणानि कर्माणि अहङ्कारविमूढात्मा अहङ्कारेण विमूढः आत्मा कर्ता अहमिति मन्यते इति तत्र उक्तम्। कर्माणि सर्वाण्यपि प्रकृतेः क्रियमाणानि सन्ति। प्रकृतेः कारणानि प्रकृतेः परिणामानि एतानि सर्वाण्यपि। शरीर स्थूलशरीरं स्थूलशरीरः तर्वात स्थूलशरीरम् एवमेव कोशाः सर्वे अन्नमयकोशः मनोमयकोशः प्राणमयकोशः एते सर्वे अपि प्रकृतेः परिणामवशादेव उत्पन्नानि खलु। प्रकृतेः परिणामवशादेव शरीरेन्द्रियसङ्घातः।
एतत् अयं शरीरेन्द्रियसङ्घातः कर्ता, परन्तु वयं किं चिन्तयामः, अहं जीवः, अहमेव कर्ता इति। अत्र आत्मनि एतानि कर्माणि सर्वाण्यपि अध्यारोपितानि इति। अत्र अत्र अध्यासः इति शब्दं वयं जानीमः। अत्र आत्मनि एतानि सर्वाणि अध्यारोपितानि, परन्तु कर्ता कः इत्युक्ते अहङ्कारः एव कर्ता इति अत्र विवक्षितः। एवं विविधाश्च पृथक् चेष्टाः दैवं चैव अत्र पञ्चमम्। पृथक् चेष्टा इत्युक्ते नानाप्रकाराः चेष्टाः इन्द्रियाणाम् अनुसारेण। हस्त हस्त हस्तम् एकं वस्तुं गृह्णाति, एवमेव रसनेन्द्रियं किमपि रसनानुभूतिं रसनानुभवः तत्र रसनेन्द्रिये भवति। एवं सर्वेषु इन्द्रियेषु तेषां तेषां कर्माणि पृथक् पृथक् भवन्ति खलु। एवं पृथक् चेष्टाः दैवञ्च अत्र पञ्चमम्। एवं पञ्च अत्र कारणानि अत्र उक्तानि, अस्मिन् श्लोके पञ्च उक्तानि। अत्र कथं कस्मात् कारणात् उक्तानि इत्युक्ते एतानि सर्वाण्यपि प्रकृतेः परिणामानि इति, परिणामाः इति वक्तुम्। अनन्तरश्लोकं पठतु श्रीनिवास। शरीरवाङ्मनोभिः। शरीरवाङ्मनोभिर्यत् sorry. शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्याय्यं वा विपरीतं वा पञ्चैते तस्य हेतवः। शरीरवाङ्मनोभिः इति एकः शब्दः। शरीरवाङ्मनोभिः अर्थात् शरीरं, वाक्, मनः। शरीरवाङ्मनांसि इति खलु। शरीरं, वाक्, मनः इति शरीरवाङ्मनांसि, तैः शरीरवाङ्मनोभिः इति तृतीय बहुवचनं। शरीरवाङ्मनोभिः यत् कर्म प्रारभते नरः, नरः इत्युक्ते कर्ता, मनुष्यः, न्याय्यं वा विपरीतं वा पञ्च एते तस्य हेतवः। एते इत्युक्ते पूर्वोक्तश्लोके उक्तानि पञ्च कारणानि एव अत्र हेतवः। किम् अत्र वाक्यं किम् इत्युक्ते, नरः, मनुष्यः अथवा कर्ता शरीरवाङ्मनोभिः यत् कर्म प्रारभते, न्याय्यं वा विपरीतं वा कर्म प्रारभते, तस्य एते पञ्च हेतवः भवन्ति इति। एते पञ्च हेतवः भवन्ति इति। नरः, कर्ता। शरीरवाङ्मनोभिः इत्युक्ते अस्माकं कर्माणि त्रिविधानि खलु। शारीरं, कायिकं, न कायिकं न, शारीरं वाचिकं कायिकम् इति। शारीरं वाचिकं कायिकम् इति कर्माणि त्रिविधानि भवन्ति खलु। एवं मानसं कर्म अथवा मानसिकं कर्म इति वदामः। मानसिकं कर्म इत्युक्ते कीदृशम्? अस्माकं मनसि द्वेषः वर्तते, रागः वर्तते, द्वेषः, एवमेव असूया, ईर्ष्या इत्यादीनि सर्वाणि भवन्ति खलु। तानि सर्वाण्यपि मानसिककर्माण्येव। कस्यचित् विषये, कस्मिंश्चित् विषये किं द्वेषः वर्तते, कस्मिंश्चित् रागः वर्तते, एवं सर्वाणि अपि तत्र मनसः कर्माणि एव। एवं भवतु, अस्य एवं भवतु, अस्य एवं भवति इति अस्माकं मनसि चिन्ता भवति। तानि सर्वाण्यपि मानसिककर्माण्येव। एवमेव वाचिकं कर्माणि अन्यानि अस्माभिः दृष्टान्येव। शारीरं कर्म इत्येवं यत् कर्म प्रारभते, प्रारभते इत्युक्ते आरभते मनुष्यः, इन्द्रियाणां चेष्टाः, एताः सर्वाः अपि इन्द्रियाणां चेष्टाः एव। न्याय्यं वा विपरीतं वा। न्याय्यम् इत्युक्ते न्यायादनपेतं न्याय्यम् इति। धर्म्यं वत्। धर्म्यम् इत्युक्ते धर्मात् अनपेतं धर्मम् इति। धर्म्यं वा अधर्म्यं वा इत्यपि वक्तुं शक्नुमः। न्याय्यं वा विपरीतं वा इत्युक्ते धर्म्यं वा अधर्म्यं वा इति। धर्म्यं धर्मादनपेतम् अर्थात् धर्मयुक्तमेव, धर्मबद्धमेव इति। धर्मबद्धमेव इति। धर्म्यम् इत्युक्ते धर्मबद्धमेव, न्याय्यम् इत्युक्ते न्यायबद्धमेव इति। विधिप्रतिषेधलक्षणं भवति खलु। कर्माणि कर्माणि वेदे वेदे एतानि विहितानि, एतानि निषिद्धानि इति तत्र वेदेषु वर्तते खलु। एतानि कर्माणि निषिद्धानि, एतानि विहितानि। तत्र विधिनिषेधः कुत्र दृश्यते इत्युक्ते वेदेषु दृश्यते। एवं न्याय्यं वा विपरीतं वा, धर्म्यं वा किं तत्र शास्त्रीयं वा अशास्त्रीयं वा इति। शास्त्रीयं वा अशास्त्रीयं वा कर्म
तेषां सर्वेषामपि अथवा तस्य कर्मणः सर्वस्य तस्य कर्मणः एते पञ्च तस्य हेतवः कारणानि। एते पञ्च इत्युक्ते पूर्वश्लोके उक्तानि अर्थात् किम् अधिष्ठानं तथा कर्ता करणं च पृथग्विधं विविधाश्च पृथक् चेष्टा इति पूर्वश्लोके उक्तानि खलु तानि एव कारणानि। यद्यत् कर्म करोति मनुष्यः यद्यत् कर्म मनुष्यः करोति अथवा कर्ता करोति तेषां सर्वेषां कर्मणाम् एते पञ्च एव एतानि पञ्च एव कारणानि अथवा एते पञ्च हेतवः इति अत्र विषयः। अत्र इदानीं त्रयः श्लोकाः पठिताः तत्र फलमिति मन्ये। कश्चित् प्रश्नः वर्तते वा? प्रश्नाः न सन्ति आचार्य, परन्तु अ, मम एकः सन्देहः अस्ति। अ, लघुन्यासे इति उक्तम् अग्निर्मे वाचि श्रितः वाक्हृदये हृदयं मयि करेक्ट्। अहममृतेः अमृतं ब्रह्मणि। अ, अ, अस्माकं सर्वाणि अन्यमन्त्रे कर्माण्यपि अन्यमन्त्रे अ, सू सूर्यो मे चक्षुषि श्रितः चक्षुरुहृदये हृदयं मयि अहममृतेः अमृतं ब्रह्मणि। चक्षुस्थाने सूर्यः अधिदेवता करेक्ट् आदिदेवता। करेक्ट्। परन्तु चक्षुः सूर्यः एव अधिदेवता। सर्वाणि कर्माणि ब्रह्मप्राप्तये भवन्तु इति तस्य सन्देशः इति। सर्वाणि कर्माणि यानि यानि कर्माणि अस्माकम् इन्द्रियैः क्रियन्ते तानि सर्वाणि कर्माण्यपि ब्रह्मप्राप्तये भवन्तु उत्तमानि कर्माणि भवन्तु युक्तानि एव सत्त्वगुणयुक्तानि एव कर्माणि भवन्तु इति तत्र सन्देशः। हृदयं मयि अहं तत् मन्त्रं न जानामि। पुनः पठतु। हृदयं मयि अहममृतेः अमृतं आ, ब्रह्मणि। अमृतं ब्रह्मणि इत्युक्ते सर्वाणि कर्माणि अस्माकं सर्वाणि कर्माण्यपि ब्रह्म प्राप्तये एव भवन्तु अर्थात् चित्तशुद्धिद्वारा ज्ञानप्राप्तये भवन्तु इति तत्र सन्देशः इति तत्र सन्देशः इति मन्ये। परन्तु सायणाचार्याणां भाष्यं द्रष्टव्यं भवति सम्पूर्णव्याख्यायाः कृते। चक्षुस्थाने अपि पायुस्थाने अपि सूर्यः अधिदेवता इति। वायुस्थाने सूर्यः कस्मात् भवति इति अहं न जाने। कथं पायोः सूर्यस्य कः सम्बन्धः इति आलोचनीयं भवति। पायोः सूर्यस्य कः सम्बन्धः इति। चक्षुः सूर्यस्य सम्बन्धः वर्तते, परन्तु पायोः अपि सूर्यस्य सम्बन्धः वर्तते। अत्र तेषां व्याख्याने मधुसूदनसरस्वत्याः व्याख्याने किं वाक्पाणिपादपायूपस्थानां वह्नि इन्द्र उपेन्द्र मित्र प्रजापतयो इति लिखितः। प्रजापतयः मित्र इत्युक्ते सूर्यः एव। प्रजापतिः स्पष्टमेव प्रजापतिः उपस्थेन्द्रियस्य अधिष्ठानदेवता इति। परन्तु अत्र मित्रः सूर्यः कथं पायु इन्द्रियस्य अधिष्ठानदेवता कथं भवति इति किञ्चित् चिन्तनीयं भवति। एवम्। अनन्तरं तदेव वा? हलो। हा, तदेव एकः सन्देहः। हम्म। धन्यवादः आचार्य। ओके, तर्हि विरमामः। उत्तमः संशयः। प्रथमवारं वेदवचनं किञ्चित् श्रुतम् अस्माभिः सर्वैः। ओके, धन्यवादः। तर्हि विरमामः। हरिः ओम् तत्सत्।